मृदपि च चन्दनस्मिन् देशे ग्रामो ग्रामः सिध्वनं सिध्वनं यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामाः रामाः श्रीरामाः रामाः। हरिमन्दिरम् इदं खिलशरीरं धनशक्तिजनसेवायै धनशक्तिजनसेवायै यत्र च क्रीडायै वनराजः धेनोर्माता परमा शिवा परमा शिवा। नित्यं प्रातः शिवगुणगानं दीपनुतिः खलु शत्रूपरा शत्रूपरा। मृदपि च चन्दनस्मिन् देशे ग्रामो ग्रामः सिध्वनं सिध्वनं यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामाः रामाः श्रीरामाः रामाः। भाग्यविधायी निजार्जितकर्मा यत्र श्रमः श्रियमार्जयति श्रियमार्जयति। त्यागधनानां तपोनिधीनां गातां गायति कविवाणी कविवाणी। गङ्गाजलमिव नित्यनिर्मलं ज्ञानं शंसति यतिवाणी यतिवाणी। मृदपि च चन्दनस्मिन् देशे ग्रामो ग्रामः सिध्वनं सिध्वनं यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामाः रामाः श्रीरामाः रामाः। यत्र हि नैव स्वदेहविमोहा युद्धरतानां वीराणां वीराणां यत्र हि कृषकः कार्यरतः सन् पश्यति जीवन साफल्यं साफल्यं पश्यति जीवन साफल्यं साफल्यं। जीवनलक्ष्यं न हि धनपदवी यत्र च परशिव पदसेवा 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 पदसेवा। मृदपि च चन्दनस्मिन् देशे ग्रामो ग्रामः सिध्वनं सिध्वनं यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामाः रामाः बालाः सर्वे श्रीरामाः रामाः।